जय जगन्नाथ। चन्दनयात्रायां मदनमोहनस्य शोभायात्रां च योगदानार्थं मनः सर्वदा उत्साहितं उत्कण्ठितं च। तदर्थं सायङ्काले अहं पाटवस्त्रं परिधान्य किञ्चित् फलानि खादित्वा मस्तके चन्दनं च धारयित्वा श्रीमन्दिरम् अभितः अग्रसरः अभवम्। यदा अहं श्रीमन्दिरे तिष्ठामि तदा मदनमोहनस्य शोभायात्रा बडदाण्डे अपि तिष्ठति। आडम्बरप्रियः जगन्नाथः भक्तगणकोलाहलः वाद्यनृत्यसङ्गीतादि शोभायात्राभ्यां विना श्रीमन्दिरात् पादौ न निक्षिप्यति। प्रतिवर्षंवत् आकर्षणीये दोलायमाने मणिविमाने मदनमोहनः भूदेवीः श्रीदेवीः रामकृष्णः पञ्चमहादेवैः च सह वर्णाढ्यशोभायात्रायां निर्गतवन्तः। आह कि सुमधुरं तत् भजनस्य स्वरः, आह कि सुगन्धितचन्दनकर्पूरस्य गन्धं, छत्रतासं आलडचामराणां कियत् मनोहर तद्दृश्यं। नूनं देवता अप्सराः गन्धर्वकिन्नरादि वरदाण्डे उपस्थिता इति अनुमीयते। अन्ते च सर्वदेवताभ्यः च जलक्रीडानिमित्तं चापरथे विराजमाने सति दिवसचापं समाप्तम् अभवत्।